कूष्माण्ड देवता गच्छ कूष्माण्डफलं मोक्ष्वा यजमानस्याः कूष्माण्ड देवता गच्छ कूष्माण्डफलं मोक्ष्वा यजमानस्याः राजाधिराजाय प्रशंससाहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्याः లాగండి పైకి లాగండి నువ్వు రాకో వెనకకు ఏ బాబు వెనకకు లాగండి श्रवणाय महाराजाय नमः योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुवान् भवति चन्द्रभावा अपां पुष्पा पुष्पवान् प्रजावान् पशुवान् भवति अस्य यमानस्य आयतनवान् भवति आयतनं वेद आयतनवान् లాగా బాబు లాగండి ఇంకా లాగాల ఇక్కడ కూడా లెఫ్ట్ రైట్ రెండు దిక్కులు లాగండి లాగాలి भवति आयतनवान् भवति లాగండి आयतनवान् भवति यो अग्निराजतनं वेद आयतनवान् भवति ఆగండి తర్వాత ఆగండి आयतनवान् भवति